रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुञ्च प्रणमामि पुनः पुनः। उपस्थिताः समेऽपि छात्राः अथ च अन्ये च विद्वांसः। अद्याहं भगवतः कृपया पुनः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां समेषां पुरतः समुपस्थितोऽस्मि। तत्र इतः पूर्वं कारिकाद्वये व्यक्तेः संज्ञात्वं संगित्वं वा जातेः संज्ञात्वं संगित्वं वा इति प्रतिपादितम्। तत्र शब्दः एकः अनेकः वा इति शब्दैकत्ववादे जाति व्यक्ति व्यवहाराभावेन तन्मूलकपक्षभेदा संभवेपि शब्द नानात्ववादे जाति व्यक्ति भेद मूलकं मतभेदं भवितुं शक्नोति। अर्थात तात्पर्यं मतकथनस्य तात्पर्यमिदमस्ति यद् येषां मते शब्दः एकः एव तन्मते जातेः संज्ञात्वं संगित्वं वा व्यक्तेः संज्ञात्वं संगित्वं वा इत्यत्र इति विचारः न भवितुं शक्नोति। किन्तु येषां मते शब्दः अनित्यः तन्मते संज्ञासंगिभावः शब्दे भवति जातौ वा भवति इत्यादि विचारः भवितुं शक्नोति। अतः इदानीम् आचार्यः इदम् उपस्थापयति यद् शब्दः नित्यः अनित्यः वा अस्ति। एतन्मते महान् विचारः। केषाञ्चित् आचार्याणां मते शब्दः नित्यः अस्ति, केषाञ्चित् आचार्याणां मते दार्शनिकानां च मते शब्दः अनित्यः अस्ति। अतः वस्तुतः कः सिद्धान्तः केषां मते समीचीनः इत्यादि विषये आचार्यः उपस्थापयितुमिच्छति यद् वस्तुतः शब्दः नित्यः अनित्यो वा। तत्र शब्दानित्यानित्यत्वविषये पूर्वमहं न्यायदर्शने यत् प्रतिपादितमस्ति तत् प्रतिपादितेषु कश्चन अंशः उपस्थापयितुमिच्छामि। यद् नैयायिकाः न्यायदर्शनवादिनः किं तात्पर्यं किं कारणं विद्यते यत् कारणमादाय शब्दस्य अनित्यत्वं प्रतिपादयन्ति। तत्र विचारितः वर्तते यत् समेषां मते आप्तोपदेशः शब्दः प्रमाणं भवति। आप्तोपदेशः यः शब्दः सः शब्दः प्रमाणं भवति। किन्तु सः शब्दः किं नित्यः भवति? यः आप्तोपदेशरूपः शब्दः प्रमाणमस्ति सः शब्दः वस्तुतः नित्यः अथवा अनित्यः एतद्विषये भवति प्रतिपत्तिः भवति संशयः। तत्र केचन आचार्याः कथयन्ति यद् आकाशगुणः शब्दः विभुः अभिव्यक्तिधर्मकः इति। आकाशगुणः शब्दः विभुः वर्तते, व्यापकः अस्ति, नित्यः अस्ति, अथ च अभिव्यक्तिधर्मकः अस्ति। अर्थात शब्दस्य अभिव्यक्तिः भवति, शब्दस्य उत्पत्तिर्न भवति। यस्य उत्पत्तिः भवति तत्र तु अनित्यत्वम् अवश्यमेव। अतएव उक्तं यद् शब्दः विभुः नित्यः अभिव्यक्तिधर्मकः। तो येषां मते शब्दः अभिव्यक्तिधर्मकः
तन्मते शब्दः नित्यः। तत्रैव अन्ये दार्शनिकाः कथयन्ति यद् गन्धादिशः वृत्तिद्रव्येषु सन्निविष्टः गन्धादिवत् अवस्थितः अभिव्यक्तिधर्मपरकः शब्दः इति सांख्यानामिदं मतं वर्तते। अन्ये च आकाशगुणः शब्दः उत्पत्ति निरोधधर्मकः बुद्धिवत् इति अन्ये आचार्याः सांख्याचार्याः कथयन्ति। महाभूतसंक्षोभजः शब्दो अनाश्रितः उत्पत्तिधर्मकः निरोधधर्मकः शब्दः अर्थात अनित्यः इति अन्ये आचार्याः कथयन्ति। एवं सति केचन आचार्याः शब्दस्य अनित्यत्वं प्रतिपादयन्ति, केचन आचार्याः शब्दस्य नित्यत्वं प्रतिपादयन्ति। अतः भवति यत्र सन्देहः भवति यत्र संशयः यद् वस्तुतः शब्दः नित्यः वर्तते शब्दः अनित्यो वा। एतद्विषये न्यायसूत्रकारेण कथयति यद् शब्दः अनित्यः। कारणमस्ति आदिमत्वात् ऐन्द्रियकत्वात् कृतकवत् उपचाराच्च इति हेतुत्रयं सूत्रेऽस्मिन् आदिमत्वात् ऐन्द्रियकत्वात् कृतकवद् उपचाराच्च इति सूत्रे हेतुत्रयं एतेन हेतुत्रयेण शब्दानाम् अनित्यत्वं प्रतिपादयन्ति। अन्येपि हेतवः सन्ति क्रमेषु सूत्रेषु। तत्र आदिमत्वात् इत्यस्य इदं तात्पर्यं यद् आदिः योनिः कारणम् इति। आदीयते अस्मादिति आदिः अर्थात् कारणवत् अनित्यम्। शब्दः कारणमस्ति। शब्दः आदिमत्वात् आदिः योनिः कारणत्वात् इति शब्दः अनित्यम्। कारणत्वं कथं तो संयोग विभागजन्यः शब्दः संयोग विभागजन्यः वायु संयोग विभागयोः जन्यः वायु संयोग विभागजन्यः शब्दः कारणवत्वात् अनित्यः। परञ्च अथ च उत्पत्तिधर्मकत्वात् अनित्यः शब्दः इति। तो उत्पत्तिधर्मकत्वात् शब्दः अनित्यः इति न विनाशधर्मकः नास्ति इति। अतः एतद्विषयेऽपि सन्देहः किम् उत्पत्तिकारणं संयोगविभागौ शब्दस्य अथवा शब्दस्य अभिव्यक्तिकारणं संयोगविभागौ इति। शब्दस्य उत्पत्तिकारणमस्ति शब्दस्य उत्पत्तिकारणं संयोगविभागौ आहोषित शब्दस्य अभिव्यक्तिकारणं संयोगविभागौ इत्यत्र संशयः। अतः अग्रे उक्तम् ऐन्द्रियकत्वादिति। ऐन्द्रियकत्वात् इंद्रिय प्रत्यासत्तिग्राह्यः ऐन्द्रियकः। इंद्रिय प्रत्यासत्तिग्राह्यः ऐन्द्रियकः। इंद्रियेण यस्य ज्ञानं भवति इंद्रियेण यस्य ग्रहणं भवति तस्य अनित्यता। यथा घटस्य चक्षुरेन्द्रियेण ग्रहणं भवति ज्ञानं भवति अतः घटस्य अनित्यता। एवमेव कर्णेन्द्रियेण शब्दस्य ज्ञानं भवति अतः शब्दोऽपि अनित्यः। ऐन्द्रियकत्वात् शब्दः अनित्यः इति। एवमेव कृतकवद् उपचारात् अनित्यवद् अस्य व्यवहारः भवति।
शब्दस्य व्यवहारः अनित्यवदेव भवति। कथं? यथा शब्दं माकारसीः, शब्दकारी अयं माणवकः। एवं सति शब्दकारी अयं माणवकः शब्दकारी क्री धातोः अर्थः उत्पत्त्यनुकूलो व्यापारः, उत्पत्त्यनुकूल व्यापाराश्रयः शब्दः वर्तते। अतः कृतकवत् उपचारः व्यवहारः भवति शब्दे, अतः शब्दः अनित्यः इति। एवं रीत्या नैयायिकाः प्रतिपादयन्ति यद् शब्दः अनित्यः। अहं तु मात्र उदाहरणरूपेण एकं सूत्रम् उक्तवान् अस्मि। न्यायसूत्रे द्वितीय अध्याये द्वितीय पादतः आरभ्य शब्दानित्यत्व परीक्षा प्रकरणमेकं विद्यते। तत्र यद् त्रयोदश सूत्रतः आरभ्य एकोनचत्वारिंशत् सूत्रं यावत् शब्दानित्यत्व प्रकरणं तत्र विद्यते। शब्दानित्यत्व प्रकरणे षड्विंशतिर्वा सूत्राणि सन्ति। यैः सूत्रैः माध्यमेन शब्दस्य अनित्यत्वं प्रतिपादितं वर्तते। एवमेव मीमांसानयेपि मीमांसानये शब्दः नित्यः। तत्र उक्तं वर्तते यद् गौः इत्यत्र कः शब्दः इति प्रश्नम् उपस्थाप्य उक्तं गकार औकार विसर्जनीयाः इति भगवान् उपवर्षः। अर्थात कः शब्दः? तो गकार औकार विसर्जनीयाः इति शब्दः इति। अर्थात अन्ते उक्तं गकारादि व्यतिरिक्तः अन्यः यः गोशब्दः अस्ति, गकारादि व्यतिरिक्तः अन्यः यः गोशब्दः अस्ति, यतो अर्थप्रतिपत्तिः स्यात्, अर्थप्रतिपत्तिः भवति, सः शब्दः अंतर्हिते शब्दे स्मरणात् अर्थप्रतिपत्तिश्च। एवं रीत्या शब्दस्य नित्यत्वं प्रतिपादितं, किंतु बहुषु सूत्रेषु मीमांसा सूत्रकारेणापि शब्दस्य अनित्यत्वं प्रतिपादितं। यथा तस्य सूत्रमस्ति, एकं सूत्रमस्ति करोति शब्दात्। करोति शब्दात् इदं सूत्रम् अनेन सूत्रमाध्यमेन, अनेन सूत्रेण मीमांसाचार्यैः शब्दस्य अनित्यत्वं प्रतिपादितं। तात्पर्यमिदमस्ति यद् शब्दं कुरु मा शब्दं कारसीः इति व्यवहारतारः प्रयुञ्जते न ते नूनम् अवगच्छन्ति सः एव अयं शब्दः। एवमेव इको यणच इत्यादि स्थलेपि इकारस्य स्थाने यकाररूपः यण विधीयते। अतः एतस्माद् कारणादपि शब्दः अनित्यः। तत्र लिखितमपि प्रकृतिविकृत्योश्च दध्यते इत्यत्र इकारः प्रकृतिः, यकारः विकृतिः इति गम्यते। प्रकृतिविकृत्योश्च इत्यत्र अपि च दध्यते इत्यत्र इकारः प्रकृतिः, यकारः विकृतिः इति उपदिशन्ति आचार्याः। एवं सति यद् विक्रियते तद् अनित्यं भवति। यतः इकारस्थाने यकारः विक्रियते, अतः शब्दः
अनित्यः इति। भाष्ये लिखितमपि वर्तते इकारादेः स्थाने यण् यकारादयः अचि अकारादिषु परेषु सत्सु भवति। अतः इकार सादृश्यं च यकारस्य तालुस्थानरूपकत्वमिति स्फुटम् अवगम्यते। तथा च शब्दः अनित्यः। एवं रीत्या मीमांसा शास्त्रेपि बहुषु सूत्रेषु पूर्वं शब्दस्य शब्दानित्यत्वस्य उपस्थापनं कृतं, किन्तु अन्ते शब्दस्य मीमांसानये शब्दस्य नित्यता साधिता। परञ्च षड्विंशतिसूत्रेषु आचार्यैः गौतमैः शब्दस्य अनित्यत्वमेव प्रतिपादितं। तत् सर्वं विचारं मनसि निधाय एकस्यामेव कारिकायाम् आचार्यः भर्तृहरिः ब्रवीति कथयति यद् कार्यत्वे नित्यतायां वा शब्दः कार्यः स्यात् शब्दः नित्यो वा स्यात्। यतो हि शब्दः कार्यः इति षड्विंशतिसूत्रेषु निर्धारितं वर्तते न्यायनये यद् शब्दः अनित्यः इति। अनेकेषु सूत्रेषु शब्दस्य अनित्यत्वं प्रतिपाद्य अन्ते शब्दस्य नित्यता साधिता जैमिनी मीमांसायाम्। अतः तस्य कथितं नित्यतायां वा। एवमेव केचित् एकत्ववादिनः केचन जनाः स्वीकुर्वन्ति यद् शब्दः एकः एव। एवमेव केचन जनाः स्वीकुर्वन्ति शब्दः न एकः किन्तु अनेकः। कार्यत्वे नित्यतायां वा केचित् नानात्ववादिनः शब्दः नित्यः अनित्यो वा शब्दः एकः इति केचित् एकत्ववादिनः सन्ति। शब्दः नित्यः अनित्यो वा शब्दाः अनेके भवन्ति नानात्ववादिनः सन्ति। नानात्ववादिनां मते जातौ संज्ञा संगी वा व्यक्तौ संज्ञा संगी वा इति व्यवहारः भवितुं शक्नोति, किन्तु एकत्ववादिनां मते जातौ संज्ञा संगित्वं वा व्यक्तौ संज्ञा संगित्वं वा इति व्यवहारः कदापि न भवितुं शक्नोति। एवं सति एषां मते शब्दः अनित्यः तन्मते एव अयं विचारः वर्तते यद् संगित्वं जातौ वर्तते व्यक्तौ वा अथवा संगित्वं संज्ञात्वं जातौ वर्तते व्यक्तौ वा। यतः नैयायिकाः घटपटादिवत् करणजन्यानां प्रत्यर्थं भिन्नानां स्वगत सजातीय विजातीय भेद विशिष्टानां गवादि शब्दानां प्रत्यक्षमेव नानात्वं वदन्ति। मीमांसकाः काचाटातापादीनां नित्यानां विभूनां वर्णानां स्वगत सजातीय भेदरहितानामपि विजातीय भेदवतां नानात्वं वदन्ति। अतः तेषां मते व्यक्तिभेद स्वीकारेण सह एव अयं शब्दः इति अनुगमाय जाति स्वीकारः आवश्यकः। अतः तन्मते अयं विचारः यद् संज्ञात्वं जातौ वर्तते व्यक्तौ वा संगित्वं जातौ वर्तते व्यक्तौ वा, किन्तु येषां मते एकः एव शब्दः केचित् एकत्ववादिनः इति आचार्याः उक्तं। यद् केचन दार्शनिकाः एकत्ववादिनः सन्ति, अर्थात् शब्दः एकः एव इति स्वीकुर्वन्ति। यस्मिन् मते शब्दः एकः एव तन्मते
अयं विचारः कदापि न भवितुं शक्नोति यद् संज्ञात्वं शब्दे व्यक्तौ वर्तते अथवा जातौ वर्तते अथवा संगित्वं जातौ वर्तते व्यक्तौ वा अयं विचारः एकत्ववादिनां मते न भवितुं शक्नोति। एवं रीत्या आचार्य भर्तृहरिः दर्शनान्तरीय सिद्धान्तं मनसि निधाय एव अयं विचारः अमुं विचारम् उपस्थापितवान्। व्याकरणनये अयं विचारः न वर्तते इति। भवतु अग्रिमा कारिका विद्यते यद् पदभेदेपि वर्णानाम् इदानीं स्वमतम् उपस्थापयति। स्वमतम् उपस्थापयन् आह इदं पद्यमिति। पदे भेदेपि वर्णानाम् एकत्वं न निवर्तते वाक्येषु पदमेकञ्च भिन्नेष्वपि उपलभ्यते। अन्वयः वर्तते अस्याः कारिकायाः यद् पदे वर्णानां भेदेपि एकत्वं न निवर्तते भिन्नेषु वाक्येषु अपि एकं पदञ्च उपलभ्यते। इतः पूर्वं दर्शनभेदेन शब्दस्य एकत्वं नानात्वञ्च साधितं प्रतिपादितं। तयोः एकत्ववादमपि तयोः सिद्धान्तयोः एकत्ववादात्मकः सिद्धान्तः वैयाकरणानाम् अतः स्वमतम् इदानीम् एव उपस्थापयति। इतः पूर्वं तु मीमांसकानां नैयायिकानां बौद्धानाम् अथ च सांख्याचार्याणां मतमेव उपस्थापितवान् आचार्यः। अस्याः कारिकायाः इदं तात्पर्यं यद् पदे अर्थात् घटः पदपदेन अस्माभिः गृह्यते घटः इति। तो घटः इत्यादौ वर्णानां भेदेपि स्पष्टः एव प्रतीयते सुस्पष्टत्वेन प्रतीयते यद् घटः इति पदसंज्ञकः अस्मन्मते एकं पदम्। किन्तु अत्र वर्णानां भेदः वर्तते। वर्णचतुष्टयस्य समभिव्यारः अत्र घकारः अकारः टकारः अकारः इति। तो पदे अर्थात घटः इत्यादि पदे वर्णानां घकार टकार अकारादीनां स्वगत अवयवानां भेदेपि अर्थात अनेकत्वेपि पदस्य एकत्वं घटः इति एकं पदं घटः इति एकस्मिन् पदे वर्णानाम् अनेकत्वं अनेक वर्णानाम् अनेकत्वं प्रतीयते। अतः वर्णसमुदायात्मके घटः इत्यादौ सुबन्ते तिङन्ते वा पदे एकत्वम् अर्थात सजातीय द्वितीय रहितत्वम्। एकत्वम् इत्यस्य इदमेव तात्पर्यम् एकः सः एव भवति यस्य सजातीयः द्वितीयः न भवति। अतः भवतु वर्णानां भेदः स्वगत वर्णानां भेदः भवतु किन्तु एकत्वं तत्र न निवर्तते। एकत्वं न निवर्तते नापैति न त्यजति अर्थात एकत्वं तु तत्र विद्यते एव। अस्य तात्पर्यम् इत्थं ज्ञातव्यं यद् यथा शरीरम् एकम् किन्तु शरीरस्य यानि अवयवानि सन्ति शरीरस्य ये अवयवाः सन्ति करचरणादयः करचरणादीनाम् अवयवानां प्रत्येकं भिन्नत्वेपि तेषाम् अवयवानां समुदायभूतं यत् शरीरं तस्मिन् शरीरे भेदः न भवति। किं शरीरस्य ये अवयवाः करचरणादयः तेषाम् अवयवानां भेदे किं शरीरस्य भेदः भवति?
शरीरे भिन्नत्व व्यवहारः भवति किम अवयवाः अवयवी भेद साधकाः भवन्ति इति प्रश्नः वर्तते। किम अवयवाः अवयवी भेद साधकाः भवन्ति यदि अस्मिन् अवयविनि शरीरे ये अवयवाः करचरणादयः ते यदि भेद साधकाः न भवन्ति तेषां परस्पर भिन्नत्वेपि तेषां परस्पर भेदेपि तेषां परस्पर नानात्वेपि शरीरनिष्ठं यद् एकत्वं तस्य एकत्वस्य निवृत्तिः न भवति। अतएव शरीरैकत्व व्यवहारः एव तादृशी एव स्थितिः वर्तते। घटादिपदे स्वगत वर्णरूप अवयवानां भेदेपि तत् समुदायनिष्ठं यद् एकत्वं वर्तते तदेकत्वमाश्रित्य तदर्थवाचक भिन्नान् पूर्विकस्य स्वरूपस्य पदस्य स्वरूपतः एकत्वमेव भवति। अर्थात समुदायनिष्ठं यद् एकत्वं तस्य एकत्वस्य निवृत्तिः न भवति। भवतु स्वगतावयवानां भेदः स्वगतावयवानां वर्णानां परस्पर भेद सत्वेपि यह अवयवी वर्तते यह समेषां वर्णचतुष्टयानां समुदायभूतं पदं वर्तते घटः इति तन्निष्ठं यदि एकत्वमस्ति तस्य एकत्वस्य निवृत्तिः न भवति। तस्य एकत्वस्य हानिः त्यागः वा न भवति। अतः यथा लोके शरीरैकत्व व्यवहारः अवयवानां परस्पर भिन्नत्वेपि तद्वदेव व्याकरणशास्त्रेपि घटादिपदे स्वगतवर्णानां अवयव भेद स्वगतवर्णानां परस्पर भिन्नत्वेपि वर्ण रूपं यत् पदं तन्निष्ठं यद् एकत्वं तस्य एकत्वस्य निवृत्तिः न भवति तस्य हानिः न भवति इति कृत्वा अवयव भेदेपि समुदायनिष्ठं यद् एकत्वं तस्य न व्यावृत्तिः अतः तदेव उक्तं पदानां भेदेपि भेदेपि वर्णानाम् एकत्वं पदे न निवर्तते। वर्णानां भेदेपि एक पदे एकत्वं न निवर्तते न त्यज्यते नापैतीति। एवमेव आनय घटम घटम आनय आनय घटम घटम आनय अत्र वस्तुतः कः भेदः सामान्यतया कश्चन भेदः न प्रतीयते। आनय घटम कथयतु तस्यैवार्थस्य प्रतीतिः घटम आनय वा कथयतु तस्यैवार्थस्य प्रतीतिः। मात्र यदि भेदः अस्ति तदा पौर्वापर्य नियम भेदः पौर्वापर्य नियम प्रयोग भेदः। घटमान इत्यादौ या घटमान इत्यस्मिन् वाक्ये पदानां यादृशं पौर्वापर्यं तादृशं पौर्वापर्यं आनय घटम इत्यत्र नास्ति। अतः मात्र पौर्वापर्य भेदः वृद्धिरादैच्य इत्यस्मिन् सूत्रे भगवता भाष्यकारेण उक्तम् आहर पात्रं पात्रम आहर आहर पात्रम पात्रम आहर अर्थः न भिद्यते मात्र पदानां पौर्वापर्यं भिद्यते मात्र पदानां पौर्वापर्य भेदः भवति किंतु अर्थे न कश्चन भेदः। एवं सति पद भेदेपि वाक्यनिष्ठं यद् एकत्वं तस्य एकत्वस्य निवृत्तिः न भवति। तात्पर्यमिदमेव इदमेव प्रतिपादयितुमिच्छति आचार्यः
वृद्धिरादैचित्यस्मिन् सूत्रे भगवता भाष्यकारेणापि इदमेव सिद्धान्तयितुमिच्छति यद् आहार पात्रं कथयतु पात्रम आहार वा कथयतु अर्थे न भेदः मात्र पदानां पौर्वापर्य भेदः। तो पदानां पौर्वापर्य भेदात् किम अर्थे हानि भवति या अर्थे बोधे कश्चन किंचित वैलक्षण्यमस्ति नास्ति किंचित वैलक्षण्यम। अतः पदानां पौर्वापर्य भेदेपि वाक्यनिष्ठं यद् एकत्वं तस्य एकत्वस्य निवृत्तिः न भवति। अतः पदमपि एकं वाक्यमपि एकं तद्वद शब्दः अपि एकः एव। एवं रीत्या वैयाकरणानां मते पदं वाक्यं शब्दश्च सर्वत्र तन्निष्ठम् एकत्वं कदापि नापैति। अथवा इदमपि ज्ञातुं शक्नुमः यथा मुखस्य व्यंजकः नाना मुखस्य व्यंजकाः नाना भवन्ति। मणिः भवति, कृपाणः भवति, दर्पणश्च भवति। एवमेव अथ च उदकं जलमपि मुखं व्यञ्जयति। किन्तु उदके यदा मुखस्य अभिव्यक्तिः उदके यदा मुखम अभिव्यज्यते तदा तस्य आकृतिः भिन्ना भवति। कृपाणे मुखं तदेव वर्तते किन्तु लंबायमानं मुखं दृश्यते। एवमेव मणौ मुखस्य स्थितिः अपरा भवति। तत्र चंद्र आदित्य मुखादि प्रतिबिंबानां उपलब्धि निमित्त भेदेपि उपलब्धेः प्रतिबिंबस्य प्रतिबिंबस्य उपलब्धि निमित्तं यदस्ति तेषां निमित्तानां परस्पर भिन्नत्वेपि बिंबे न कश्चन भेदः बिंबे कश्चन भेदः न भवति। यद्यपि अत्र अहम् एकं सिद्धान्तं वदामि। बिंब प्रतिबिंबयोः मध्ये भेदः भवति अभेदो वा इत्यत्रापि महान् विचारः वर्तते। तत्र मीमांसा लेश संग्रहे बिंब प्रतिबिंबयोः मध्ये अभेदः साधितः। यद् बिंब प्रतिबिंबयोर्मध्ये भेदः नास्ति अभेदः एव। बिंबः एव स्वप्रतिबिंब रूपेण प्रतीयते तत्र अन्यः कश्चन भेदः नास्ति। एवमेव बिंबमस्ति मुखं तस्य मुखस्य यद अभिव्यक्तिः अभिव्यंजनं तत्तु प्रतिबिंबम्। तो प्रतिबिंबस्य उपलब्धि साधनानि अनेकानि सन्ति। मणिः, कृपाणम् अथ च दर्पणः उदकञ्च इति। तो मणिः मुखस्य प्रतिबिंबस्य उपलब्धि साधनं यः मणिः विद्यते तत्र प्रतिबिंबस्य प्रतीतिः भिन्नः भवति। कृपाणे प्रतिबिंबस्य प्रतीतिः भिन्ना। उदक दर्पण उदकादिष्वपि प्रतिबिंबस्य प्रतीतिः भिन्ना भिन्ना भवति। तत्र भिन्नत्वेन प्रतिभासेपि किं बिंबनिष्ठं यद् एकत्वं तद् एकत्वं प्रतिहन्यते। तस्य एकत्वस्य नाशः भवति न कदापि एकत्वस्य नाशः भवति।
बिंबनिष्ठम यद एकत्वम तद एकत्वस्य नाशः न भवति। एवमेव व्याकरणे अञ्युडित्यस्मिन् सूत्रे भगवता भाष्यकारेण एकः प्रसंगः उपस्थापितः। जाति व्यक्ति पक्षमादाय जाति व्यक्ति पक्ष विचार प्रसंगे यद अंडः दंडः अर्कः अश्वः दंडः अंडः दंडः अर्कः अश्वः। अंडः इत्यस्मिन् अंडः इति शब्दनिष्ठा अनुपूर्वी भिन्ना अस्ति। दंड शब्दस्य अनुपूर्वी भिन्ना, अर्क अश्व इत्यादि शब्दानामपि अनुपूर्वी भिन्ना भिन्ना वर्तते। तो भिन्न वर्णानाम आनुपूर्विक भिन्नेषु पदेषु युगपत देश पृथक्त्वेन काल पृथक्त्वेन वा एक कालावच्छेदेन एकस्मिन् देशे एक देशावच्छेदेन वा एकस्मिन् देशे अकारस्य उपलब्धि न भवति। भिन्नः भिन्नः किंतु किम अकारनिष्ठं यद एकत्वं तस्य एकत्वस्य विनाशः भवति। सः तदेकत्वं किं विहन्यते तदेकत्वं किम अपैति। यो हि अकारः अंडः इत्यत्र वर्तते दंडः इत्यत्र वर्तते अर्कः इत्यत्र वा वर्तते एक कालावच्छेदेन एकदेशावच्छेदेन वा न वर्तते। भिन्नः भिन्नः भिन्न भिन्न सत्वेपि उच्चारण भेदात् देश भेदात् काल भेदात् तस्य भिन्नत्वेपि किं वास्तविकम् अकारनिष्ठं यद एकत्वं तस्य एकत्वस्य निवृत्तिः तस्य एकत्वस्य हानिः भवति। केनचित् स्वीक्रियते न स्वीक्रियते। अतएव भगवता भाष्यकारेण उक्तम अञ्युण सूत्रे एकः एव अकारः शकुनिवत् सर्वत्र उपलभ्यते एकः एव अकारः अर्कवत् सर्वत्र उपलभ्यते। यथा अर्कः सूर्यः एकः एव त एकः सन सूर्यः यथा सर्वत्र उपलभ्यते तथैव अकारः एकः एव सर्वत्र उपलभ्यते। यतः एकः एव पक्षी कदाचित् अस्मिन् वृक्षे अस्ति कदाचित् तस्मिन् वृक्षे अस्ति तत्र तस्य अधिकरण भेदेपि पक्षी भेदः न भवति। परञ्च अयं दृष्टान्तः पक्षी अनित्यः वर्तते अनित्येन सह दृष्टान्तः। अतः अग्रे स्वयमेव भाष्यकारेण कथितम् एकः एव अकारः अर्कवत् सर्वत्र उपलभ्यते आदित्यवत् सर्वत्र उपलभ्यते। तो आदित्यवत् आदित्यः सूर्यः यथा एकः एव सूर्यः सर्वत्र उपलभ्यते तथैव एकः एव अकारः सर्वत्र उपलभ्यते। तात्पर्यमिदमेव यद भवतु देशभेदेन भवतु कालभेदेन अधिकरणभेदेन अकार भेद व्यवहारः आरोपित भेद व्यवहारः किंतु वास्तविकं यद अकारनिष्ठम् एकत्वं तस्य एकत्वस्य निवृत्तिः न भवति। एवं सति अस्मन् मते शब्दः अपि नित्यः शब्दः अपि एकः पदमपि एकं वाक्यमपि एकम्। अतः तदेव कथितं वाक्येषु पदम् एकञ्च भिन्नेष्वपि उपलभ्यते। भिन्नेषु अपि उपलब्ध घटमानय घटं पश्य गामानय गां बधान इत्यादिषु एकं पदं तदेव इदं पदम् इत्यभेदेन व्यपदिश्यमानं सजातीय द्वितीय रहितं घटः इत्यादिकम् उपलभ्यते अनुभूयते। किंतु कालभेदेन प्रयोग देश भेदेन प्रतीति भेदेपि पदस्य एकत्वमिति नानात्वमिति। वाक्येषु पदम एकञ्च भिन्नेषु अपि उपलभ्यते। इदमेव तात्पर्यं भर्तृहरेः अत्र विद्यते। अस्याः कारिकायाः तात्पर्यं प्रत्याहार सूत्रेपि अर्थात
चतुर्दश सूत्र व्याख्यान प्रसंगे अयुणेव सूत्रे तत्रुक्तम भगवता भाष्यकारेण तत्रानुवर्ति निर्देशे सवर्णाग्रहणम अनत्वात् प्रसंगे एकत्वात् अकारस्य सिद्धमिति। एकत्वाद् अकारस्य सिद्धमिति इदं वाक्यं भगवता भाष्यकारस्य। तो एकत्वाद् अकारस्य सिद्धम एतेन किं प्रतिपादितम्, एतेन किं साधयितुमिच्छति। तो एतेन इदमेव साधयितुमिच्छति आचार्यः यद भवतु अर्कदंड घट इत्यादि देश भेदात काल भेदाद व उच्चारणगत काल भेदात अकारे भेदः किंतु तन्निष्ठम यद वास्तविकम एकत्वम तस्य एकत्वस्य निवृत्ति ही न कदापि भवति अथ न भवितुम अर्हति। तथा स्थिति पदस्य वर्तते तथा स्थिति शब्दस्य विद्यते तथा स्थिति वाक्यस्य वर्तते अस्मन् मते इयमेव स्थितिः। अतः भवतु न्याय मते शब्दः अनित्यः, भवतु वाक्यम अनित्यम पदंच अनित्यम भवतु, किंतु शब्दस्य वस्तुतः शब्द पदेन वस्तुतः अभिप्रेतः कः अस्मन् मते यदि विचार्यते यत् वस्तुतः शब्दस्य लक्षणं किमस्ति। यतो हि प्रथमे एव पस्पसाह्निके एव भाष्यकारेण पृष्टं यद् गौः इत्यत्र कः शब्दः, गौः इत्यत्र कः शब्दः। अथ च परः सन्निकर्षः संहिता इत्यस्मिन् सूत्रे उक्तं यावद् वाग् वर्तते गकारे न तावद् औकारे। एतेन किम् आगच्छति, एकत्र पृच्छति गौः इत्यत्र कः शब्दः, अथ च क्रमेण उपस्थापनं कृत्वा खण्डनं कृतम्। अनन्तरञ्च उक्तम् एनोच्चारितेन शासनालाङ्गुल ककुद खुर विषाणीनां संप्रत्ययः भवति सः शब्दः। तो एनोच्चारितेन शासनालाङ्गुल ककुद खुर विषाणीनां संप्रत्ययः भवति सः शब्दः। तस्य शब्दस्य स्वरूपं किम्, वस्तुतः तस्य शब्दस्य स्वरूपम् अस्माभिः स्फोट शब्देन प्रतिपाद्यते। एवमेव मीमांसायामपि मीमांसा भाष्ये सावर भाष्ये सः एव प्रश्नः उपस्थापितः वर्तते। तत्रापि उपस्थापितः प्रश्नः अद् गौः इत्यत्र कः शब्दः। गकार उकार विसर्जनीयाः इति भगवान् उपवर्षः इति उत्तरं तत्र वर्तते। गकार औकार विसर्जनीयाः अर्थात गकारः शब्दः औकारः शब्दः विसर्जनीयः शब्दः। एतेन किम् आगच्छति, यद् वर्णस्यैव कृते शब्दत्व व्यवहारः। गकार औकार विसर्जनीयाः इति भगवान् उपवर्षः अर्थात शब्दस्य कृते अर्थात वर्णस्य कृते एव शब्दत्व व्यवहारः। एवमेव अग्रे उक्तं श्रोत्रग्रहणे ही अर्थे लोके शब्दः प्रसिद्धः। यह श्रोत्रेन्द्रियजन्य ज्ञान विषयः भवति, लोके च अर्थबोधकः भवति। यह श्रोत्रेन्द्रियजन्य ज्ञान विषयः भवति, लोके च अर्थबोधकः भवति, सः शब्दपदेन प्रसिद्धः। ते च श्रोत्रग्रहणाः, ते च अर्थात गकार औकार विसर्जनीयाः एव श्रोत्रग्राह्याः। श्रवणेन्द्रियजन्य ज्ञान विषयः वर्णः एव भवति। वर्ण समुदायः न कदापि श्रोत्रेन्द्रियजन्य ज्ञान विषयः। परंच अत्रापि विप्रतिपत्तिः
यस्य कृते शब्दत्व व्यवहारः यः श्रोत्रेन्द्रियजन्य ज्ञान विषयः वर्णः गकारः उकारः विसर्गः इति तेन वर्णेन लोके अर्थबोधः न भवति। किंतु गकार औकार विसर्ग इति वर्णत्रयस्य समुदायभूतं यत् वर्तते सह लोके शासनादिमान पिंड रूपार्थस्य बोधकः एवं सत् यत्र भवति विप्रतिपत्तिः। यस्य कृते शब्दत्व व्यवहारः भवितुमर्हति सह तस्मिन् लोके अर्थबोधजनकता नास्ति। यस्मिन् लोके अर्थबोधजनकता भवति समुदाये यस्मिन् वर्णसमुदाये लोके अर्थविषयकबोधजनकता तस्य कृते शब्दत्व व्यवहारः न भवितुमर्हति। एवं सति वस्तुतः कः शब्दः तत्रुक्तं सावर स्वामिना यद गकारादि व्यतिरिक्तः अन्यः गो शब्दः श्रवणीय वर्तते इयं पंक्तिः गकारादि व्यतिरिक्तः अन्यः गो शब्दः अस्ति। अर्थात गो शब्दे गो इति श्रवणे गकार औकार विसर्जनीयाः एव वर्णाः तद भिन्नः एव कश्चन विलक्षणः वर्तते यस्य कृते शब्दत्व व्यवहारः अथ च यतः अर्थ प्रतिपत्तिरिति। सः कः तदा कथयति अंतर्हितः शब्दः गकार औकार विसर्जनीयाः ये श्रवणेन्द्रियजन्य ज्ञान विषयाः ते तु अंतर्हितस्य शब्दस्य व्यंजकाः सन्ति। वस्तुतः गकार उकार विसर्जनीयाः शब्दपद व्यवहार योग्याः न भवन्ति। किंतु एतेषु वर्ण समुदायेषु एतेषु यः कश्चन अंतर्हितः येन यतः अर्थ प्रतिपत्तिः यतः लोके अर्थ विषयक बोधजनकता सह शब्दः। तो कः सह शब्दः कीदृशः यः अंतर्हितः वर्तते सह एव स्फोटः। वस्तुतः स्फोटः सह एव। अतः अस्मन्मते स्फोटस्य यत् स्वरूपं ब्रह्मणः यत् स्वरूपं तदेव स्वरूपं स्फोटस्य। अतः अस्मन्मते शब्दः एकः पदमपि एकं वाक्यमपि एकम्। अतः अस्मन्मते अयं विचारः न भवितुं शक्नोति यद् संज्ञित्वं जातौ व्यक्तौ वा संज्ञात्वं जातौ व्यक्तौ वा इति। अतः अयं विचारः दर्शनान्तरीय सिद्धान्तमाश्रित्य आचार्येण उपस्थापितः अयं विचारः भवतु। अद्य अहम् अत्रैव विरमामि। भवतां समेषां कृते हृदयेन कार्तज्ञं बिभर्मि यद् भवन्तः मां श्रुतवन्तः। अथ च यदा कदा अहम् आगच्छामि अस्मिन् गणे तदा यदा कदा बलराम मुनिरपि आगच्छति। अयं जनः काश्यां वर्तते, काश्याम् इदानीं तिष्ठन्ति, काश्यां वसन्ति। मम उपरि तेषां महान् स्नेहः भवतु, धन्यवादाः। वस्तुतः अयं विचारः शब्दस्य स्वरूपं किं, केषां कस्मिन् मते न्याय दर्शन मीमांसायाम् इति दर्शनत्रये शब्दस्य किं स्वरूपम् एतद् विषये कालः अपेक्षितः वर्तते। तदा एव समे साम्नये शब्दानां स्वरूपं किमस्ति इति अस्य निर्णयः भविष्यति। भवतु। अथ च शब्दा नित्यानित्यत्व प्रसंगेपि चिन्तयन्तु। न्यायसूत्रकारेण 26 सूत्रेषु शब्दानाम् अनित्यत्वं प्रतिपादितं। तद् कथम् एकेन पद्येन
तस्य नित्यत्वस्य निर्णयः भवितुं शक्नोति। अतः भर्तृहरिः निष्कर्षेण एव एकं वाक्यम् उक्तम्, एकत्वे नित्यतायां वा इति। अयं सर्वोऽपि विषयः महद् व्याख्यानमपेक्षते, कालस्यापि अपेक्षा क्रियते। कदाचित् अन्यः यदा कश्चन समयः आगमिष्यति, स्वातन्त्र्येण एतेषां विषयाणाम् उपरि अस्माभिः विचारः करिष्यते। धन्यवादाः। नमो नमः।